आयत्यां गुणदोषज्ञः तदा त्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञो विपदा नाभिभूयते। आयत्यां गुणदोषज्ञः तदा त्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञो विपदा नाभिभूयते। तस्य अर्थः एवमस्ति। कश्चन उत्तम कार्यकर्ता कथं व्यवहारं करोति, भविष्यत्काले यद् कार्यं करणीयं कार्यस्य गुणाः के अवगुणाः के इति सः चिन्तयति। तदा त्वे क्षिप्रनिश्चयः। यदा कार्यं सन्निहितं भवति तदा अनुक्षणं निर्णयं करोति। अतीते कार्यशेषज्ञः। यद् कार्यं शिष्टं भवति तस्य किम् इति चिन्तयति। एवं यद् कार्यम् अतीतमस्ति तत्र किं शिष्टम् इति चिन्तयति। विपदा नाभिभूयते। अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः योजकस्तत्र दुर्लभः। अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः। वयम् इदानीम् एकं सुभाषितं श्रुतवन्तः। तस्य अर्थः एवमस्ति। वर्णमालायां बहूनि अक्षराणि सन्ति। तादृशम् एकम् अपि अक्षरं नास्ति मन्त्राय उपयोगः न भवति इति। एवमेव प्रपञ्चे बहु मूलानि सन्ति। तादृशम् एकमपि मूलं नास्ति औषधाय योग्यं न इति। एवमेव प्रपञ्चे बहुजनाः सन्ति। ते सर्वे अयोग्याः न। यदि कश्चन योजकः मिलति तर्हि ते सर्वे योग्याः भवितुमर्हन्ति। यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः चित्ते वाचि क्रियायां च महताम् एक रूपता यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः चित्ते वाचि
महताम् एकरूपता। इदानीं श्रुतस्य सुभाषितस्य तात्पर्यम् एवम् अस्ति। लोके द्विविधाः जनाः भवन्ति, सज्जनाः दुर्जनाः च। सज्जनानां विचारः यः भवति सा एव वाणी भवति। यथा विचारः भवति तथा वाणी भवति। यथा वाणी भवति तथा तेषां व्यवहारः भवति। ते यथा चिन्तयन्ति तथैव वदन्ति, यथा वदन्ति तथैव व्यवहारे आचरन्ति। अतः सज्जनानां विचारः, वाणी अनन्तरं व्यवहारः च समानाः भवन्ति। एतदेव सज्जनानां लक्षणम् अस्ति। आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं स ब्रह्मचारिभ्यः पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च पादं कालक्रमेण च। इदानीं श्रुतस्य सुभाषितस्य तात्पर्यम् एवम् अस्ति। एकः छात्रः सम्पूर्ण ज्ञानप्राप्तिसमये प्रकारचतुष्टयेन ज्ञानं प्राप्नोति। प्रथमपादभागम् आचार्यात् प्राप्नोति, पुनः पादभागं स्व अध्ययनेन प्राप्नोति, पुनः पादभागं सतीर्थैः सह विचारविनिमयेन चिन्तनेन च प्राप्नोति, पुनः पादभागं कालक्रमेण प्राप्नोति। एवं छात्रः सम्पूर्णं ज्ञानं प्राप्नोति। अकृत्वा परसन्तापम् अगत्वा खलनम्रता अकृत्वा परसन्तापम् अगत्वा खलनम्रता अनुत्सृज्य सतां वर्त्म यत् स्वल्पमपि तद्बहु यत् स्वल्पमपि तद्बहु अकृत्वा परसन्तापम् अगत्वा खलनम्रता अनुसृज्य सतां वर्त्म यत् स्वल्पमपि तद्बहु यत् स्वल्पमपि तद्बहु यत् स्वल्पमपि तद्बहु। इदानीं यत् सुभाषितं श्रुतवन्तः तस्य सुभाषितस्य अर्थः एवमस्ति। जीवने सज्जनैः कथं व्यवहर्तव्यम् इति एतस्मिन् सुभाषिते उक्तमस्ति। यदि एतत् सर्वमपि अकृत्वा जीवने अत्यधिकं सम्पादयति चेदपि तस्य मूल्यमेव न भवति। शृणुमः। अपार भूमि विस्तारम् अगण्य जनसङ्कुलम्
राष्ट्रं संघटनाहीनं प्रभवेन्नात्मरक्षणे अपार भूमिविस्तारम् अगण्यजनसङ्कुलम् राष्ट्रं संघटनाहीनं प्रभवेन्नात्मरक्षणे। इदानीं श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति। एतस्मिन् सुभाषिते संघटनस्य महत्त्वम् उक्तमस्ति। यद्यपि कस्मिंश्चित् राष्ट्रे विशाला भूमिः अस्ति, अपारा जनसंख्या अस्ति, तथापि तस्मिन् राष्ट्रे यदि संघटनं न भवति तर्हि तद् राष्ट्रम् आत्मरक्षणे समर्थं न भवति। एवं संघटनस्य महत्त्वम् एतादृशम् अस्ति। दानेन पाणिः न तु कङ्कणेन, स्नानेन शुद्धिः न तु चन्दनेन, मानेन तृप्तिः न तु भोजनेन, ज्ञानेन मुक्तिः न तु मुण्डनेन, दानेन पाणिः न तु कङ्कणेन, स्नानेन शुद्धिः न तु चन्दनेन, मानेन तृप्तिः न तु भोजनेन, ज्ञानेन मुक्तिः न तु मुण्डनेन। अस्माभिः श्रुतस्य सुभाषितस्य अर्थः एवमस्ति। पाणिः, पाणिः हस्तः, पाणिः दानेन शोभते, दानेन शोभते, कङ्कणेन न, केवलं कङ्कणेन पाणिः न शोभते, दानेन शोभते। शरीरस्य शुद्धिः चन्दनलेपनेन केवलं न भवति, अपि तु स्नानेन भवति। केवलं भोजनकरणेन तृप्तिः न भवति, मानेन अभिमानेन तृप्तिः भवति। मुण्डनेन मुक्तिः न प्राप्यते, केवलं मुण्डनेन मुक्तिः न प्राप्यते, ज्ञानेनैव मुक्तिः। वयम् इदानीम् एकं सुभाषितं शृणुमः। सदयं हृदयं यस्य भाषितं सत्यभूषितं, कायः परहिते यस्य कलिः तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं, कायः परहिते यस्य कलिः तस्य करोति किम्। कलिः तस्य करोति किम्।
अस्माभिः श्रुतस्य सुभाषितस्य अर्थः एवम् अस्ति, यस्य हृदयं सदयम् अस्ति, सदयं दयापूर्णम् अस्ति, यस्य भाषितं भाषितं वचनं सत्यभूषितम् अस्ति, सत्यपूर्णम् अस्ति, यस्य शरीरं परहिते निरतम् अस्ति, कायः शरीरं, यस्य शरीरं सर्वदा परहिते अन्यस्य हिते निरतम् अस्ति, तादृशस्य पुरुषस्य कलिः किं करोति? किमपि कर्तुं न शक्नोति। तादृशस्य पुरुषस्य उपरि कलेः प्रभावः न भवति। यस्य कृत्यम् न जानन्ति मन्त्रं वा मन्त्रितं परे कृतमेवास्य जानन्ति स वै पण्डित उच्यते यस्य कृत्यम् न जानन्ति मन्त्रं वा मन्त्रितं परे कृतमेवास्य जानन्ति स वै पण्डित उच्यते स वै पण्डित उच्यते। सुभाषितस्य अर्थः एवमस्ति, महापुरुषाः किं कुर्वन्ति इति न वदन्ति, ते किं कार्यं कुर्वन्ति इति न वदन्ति, तेषां चिन्तनदिक् का इति न ज्ञायते, तेषां चिन्तनक्रमः अपि न ज्ञायते, परन्तु कार्यस्य अनन्तरं महत् फलं भवति, तद्दृष्ट्वा तेषां कृतं ज्ञायते। ते किं कृतवन्तः इति फलस्य दर्शन अनन्तरं ज्ञायते। मातृवत्परदारेषु परद्रव्येषु लोष्टवत् मातृवत्परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः मातृवत् परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः स पण्डितः। श्रुतस्य सुभाषितस्य अर्थः एवमस्ति, सर्वदा पंडितः उदारदृष्ट्या पश्यति। पंडितः इत्युक्ते सज्जनः, सज्जनः अन्य भगिनीः अन्य महिलाः कथं पश्यति? अन्य भगिनीः सः मातरः इत्येव चिन्तयति, तया दृष्ट्या एव पश्यति। एवमेव बहूनां समीपे धनं भवति, सम्पत् भवति, सज्जनः कया दृष्ट्या पश्यति? सः तत् धनं, परेषां धनं मृत्तिकाम् इव पश्यति, तद्धनं मृत्तिका समाना इत्येव चिन्तयति। एवमेव प्राणिनः जीवन्ति प्रपञ्चे। प्राणिनां विषये सज्जनस्य व्यवहारः कथं भवति?
ಯಥಾ ಸ್ವಸ್ಯ ವಿಷಯೇ ಮೃದುತಯಾ ಶ್ರೇಷ್ಠತಯಾ ವ್ಯವಹಾರಂ ಕರೋತಿ ತಥೈವ ಸರ್ವ ಪ್ರಾಣಿಭಿಃ ಸಹ ವ್ಯವಹಾರಂ ಕರೋತಿ. ಏವಂ ಪಂಡಿತಸ್ಯ ದೃಷ್ಟಿಃ ಸರ್ವದಾ ವಿಶಾಲಾ ಭವತಿ. ತಾದೃಶಃ ಏವ ಪಂಡಿತಃ ಇತಿ ಉಚ್ಯತೆ. ಸುಭಾಷಿತಸ್ಯ ಅರ್ಥಃ ಜ್ಞಾತಃ ವಾ?